ओम नमो भगवते वासुदेवाय सान्द्रानन्दावबोधात्मकम् अनुपमिदं कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनः पुरुषार्थात्मकं ब्रह्मतत्त्वं तत्तावद्भाति साक्षात् गुरुभवनपुरे हन्तभाग्यं जनानां नम्राणां सन्निधत्ते सततमपि पुरैसैरनभ्यर्थितानभि अर्थान् कामानजस्रं विदर्शि परमानन्द सान्द्रां गतिं च इत्थं निशेषलभ्यो निरवधि कफल पारिजातो हरे त्वं शूद्रं संशक्रवाणि ध्रुवमिबिलषति व्यर्थि अर्थिव्रजोऽयं सूर्यस्पर्धि किरीटमूर्धजलगत् प्रोद्भासि फालान्तरं कारुण्याकुलनेत्रमात्रहसिदोल्लासं सुनासापुडं गण्डोदन्मकरावकुण्डलयुगं कण्डोज्जलत्कौस्तुभं त्वद्रूपं वनमाल्यहारवर्ल श्रीवत्सदीप्रं भजे केयूराङ्गदकङ्गणोत्तममहारत्नाङ्गुलीयाङ्गीद श्रीमद्बाहुचतुष्कसङ्गदगदा चङ्गारिपङ्गेरुकां काञ्चित् काञ्चन काञ्चिलाञ्चिदलसत्पीताम्बरालम्बिनी आलम्बे विमलाम्बुजद्युतिपदां मूर्तिं तव आर्तिच्छिदं परन्दो नामानि प्रमदभरसिन्धौ निवदिताः स्मरन्दो रूपं ते भरतकथयन्तो गुणकथाः चरन्तो ये भक्ता त्वयि खलु रमन्ते परममुन् अहं धन्यान् मन्ये समधिगत सर्वाभिलषितान् विधूय क्लेशान् मे कुरु चरणयुग्मं धृतरसं भवक्षेत्रप्राप्तो करमभिजदे पूजनविधौ भवन्मूर्त्यालोके नयनमददे पादतुलसी परिक्राणे क्राणं श्रवणमभिदे चारुचरिते ദശകം 94 തത്വജ്ഞാനോൽപത്തി ശുദ്ധ നിഷ്കാമധർമ്മൈ പ്രവര ഗുരുഗിരാ ത്വത്സ്വരൂപം പരം തേ ശുദ്ധം ദേഹേന്ദ്രിയാദി വ്യപഗതമഖില വ്യാപ്തമാവേദയന്തേ നാനാത്വസ്ഥൗര്യ कार्ष्यादि तु गुण जवपु संगदोध्यासिदं ते वह्नेर्दारुप्रभेदेषु इव महदनुदादीप्तता शान्ततादीम् आचर्याख्य अदरस्थारणि समनुमिलशिष्यरूपोत्तरार अन्यो वेदोद्भासितेन स्फुटतरपरिबोधाग्निना दह्यमाने कर्माली वासना तत्कृततनुभुवन बान्धितान्तारपूरे दाह्याभावेन विद्या शिखिनि च विरदे त्वन्मयी खल्ववस्था एवं त्वत्प्राप्तिदोऽन्यो न हि खलु निखिल क्लेशकानेरुपायः नैकान्तात्यन्तिकास्ते कृषिवदगद षड्गुण्य षट्कर्मयोगाः दुर्वैकल्यैकल्यकल्या अपि निगमपदा तत्फलान्यप्यवाप्ताः मत्तास्त्वां विस्मरन्द प्रचसति पदने यान्त्यनन्दान् विषादान् त्वल्लोकानद्यलोक क्वनु भयरकितो यत्परार्धद्वयान्ते त्वद्भीदः सत्यलोकोऽपि न सुखवसति पद्मभूपद्मनाभ एवं भावे त्वधर्माजित बहुतमसां काकदा नारकाणां तन्मे त्वं चिन्ति बन्धं वरद कृपण बन्धो कृपापूरसिन्धो यादात्या त्वन्मयस्यैव हि मम न विभो वत्स्तुतो बन्धमोक्षौ माया विद्या तनुभ्यां तव तु विरचितौ स्वप्नबोधोपमौ तौ बद्धे जीवद्विमुक्तिं गतवति च विदा तावदी तावदेको भुङ्क्ते देहद्रुमस्थो विषयफलरसानापरो निर्व्यधात्मा जीवन्मुक्तत्वमेवं विधिवजसा किं फलं दूरे तन्नामा शुद्धबुद्धेन च लघुमनस शोधनं भक्तिनोऽन्यत् तन्मे विष्णु कृशिष्टां त्वयि कृतसकल प्रार्पणं भक्तिभारं येन स्यामंशु किञ्चित् गुरुवचनमिल त्वत्प्रबोधस्त्वदात्मा शब्दब्रह्मण्यपीय पीह प्रियधी मनस त्वां न जानान्ति केचित् कष्टं वन्द्यश्रमास्ते चिरतरमिह गां बिभ्रदे निष्प्रसूतिं यस्यां विश्वाभिरामा सकलमलरहरा दिव्यलीलावताराः सच्चिन्द्रान्तं च रूपं तव न दिशग्निगदिदं तां च नावाच ब्रियासं यो यावान् यादृशो वा त्वमिति क्वम किमपि नैवागच्छामि भूमन् एवं च अनन्यभाव त्वदनुभजनमेवाद्रिये चैद्यवैरिन् तिवल्लिङ्गानां त्वदङ्घ्रि प्रियजनतसां दर्शनस्पर्शनादि भूयान्मे त्वत्प्रपूजा नदि गुण कर्मानुकीर्त्यादरोऽपि यद्यल्लभ्येद तत्तव समुपकृतं देवदासोऽस्मि तेऽहं त्वद्गेहोन्मार्जनाद्यं भवतु मम मुहुर्कर्म निर्मायमेव सूर्याग्निब्राह्मणात्मा दिशु लसितचतुर्बाहुमाराधये त्वां तत्प्रारप्रेमाद्रत्वरूपो मम सततमभीष्यन्ददां भक्तियोगकाम् ऐक्यन्ते दानकोमा व्रतनियमतपः साङ्ख्ययोगैर्दुरापं त्वत्सङ्गेनैव गोप्य किल सुकृतितमा प्रापरो न पुरानन्द
सान्द्रं भक्तेष्वन्येषु भूयस्वभिबहुमनुषे भक्तिमेव त्वमासां तन्मे त्वद्भक्तिमेव दृढय हरगदान् कृष्णपादालयेश सर्वत्र गोविन्दनाम सङ्कीर्तनं गोविन्द गोविन्द. Thank you.